श्रद्धावान् लभते ज्ञानं तत्परं संयतेन्द्रिया ज्ञानं लब्ध्वा शान्तिम् अचिरेणाधिगच्छति। अज्ञश्च श्रद्धनश्च संशयात्मा विनश्यति। नायं लोकोऽस्ति न परो नासुखं संशयात्मना। योगसन्न्यस्तकर्माण ज्ञानसञ्छिन्न संशय आत्मवन्तं न कर्माणि निबद्धन्ते धनञ्जय। तस्मादज्ञानसम्भूतं हृस्त्वां ज्ञानसिनात्मना छित्त्वेन संशयं योगं तिष्ठो तिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषदसु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे ज्ञानकर्मसन्न्यासयोग नाम चतुर्थो अध्यायः।